क्रमण संक्रमण संस्कृत संक्रमण संक्रमण वन्दे संस्कृतमातरं सर्वेभ्यः सुप्रभातं स्वस्ति श्रीशार्वरिमाघशुक्लतृतीयाः भानुवासरस्य तदनु एकविंशत्युत्तरद्विसहस्रवर्षस्य फेब्रवरिचतुर्दशदिनाङ्कस्य वार्तासु भवतां सर्वेषां हार्दं स्वागतम् इयं संस्कृतभारती तेलङ्गाणा सम्प्रति वार्ताः श्रूयन्तां प्रवाचिका शैलजा निट्टला वार्तासम्पादकः श्रीसामलमोहनः

भारते नेशनल ओपन रेस वॉकिंग चैंपियनशिप मध्ये अग्रेसरा संदीप कुमार प्रियांका गोस्वामी राहुल इदय भारत जापान देशस्य राजधान्यां टोक्यो नगरे संचाल्यमानासु, भागं ओलींप्रीडास्पर्धा अर्हतां प्राप्व

भारते करोना समये स्थगितानि सर्वविध रेल् यानानि करोनया प्रपीडितानां संख्या न्यूनतां प्राप्नोति इति कारणेन आगामि एप्रल् प्रथमदिनाङ्कात् यथापूर्ववत् प्रारब्धुं रैल्वे शाखा विचिन्तयति तेलङ्गाणायां सिकिन्द्राबाद् नगरस्य श्रीमान् चिन्तलवेङ्कटरेड्डी नाम कृषकवैज्ञानिकः डी विटमिन् सहितव्रीहेः उत्पादनं करोति ए विटमिन् सहितव्रीहिणा सह सूर्यरश्मिः मिलित्वा विटमिन् डी उत्पादनं भवति इति महोदयः कथयति अस्य सूत्रस्य अन्तर्राष्ट्रिय पेटेण्ट् निमित्तं वेङ्कटरेड्डीमहोदयः प्रयतते तेलङ्गाणायाम् आगामि मार्च् मासस्य द्वितीयसप्ताहात् सामान्यप्रजाभ्यः अपि करोनानिवारकसूचिकां प्रदातुं वैद्यारोग्यशाखा व्यचिन्तयत् प्रथमं पञ्चाशत् उपरि वयस्केभ्यः वृद्धेभ्यः दीर्घकालिकव्याधिग्रस्तेभ्यः च निवारकसूचिकां प्रदातुं निर्णयं स्व्यकरोत् इति वार्ताः अद्यतनं सुभाषितम् त्याग एको गुणश्लाघ्यः किमन्यैः गुणराशिभिः त्यागात् जगति पूज्यन्ते पशुपाषाणपादपाः भावः त्यागः एकः एव लोके श्लाघनीयः पूजनीयः च अस्ति अवशिष्टेषु अन्यगुणेषु त्यागः एव महान् भवति त्यागगुणकारणात् एव लोके पाषाणाः वृक्षाः जन्तवः चापि पूजनीयाः भवन्ति अस्तु श्वः प्रभाते नूतनवार्ताभिस्सह पुनर्मेलिष्यामः तावत्पर्यन्तं मङ्गलं भवतु धन्यवादाः ಸಂಸ್ಕೃತೇನ ಸಂಭಾಷಣಂ ಕುರು, ಸಂಸ್ಕೃತೆ ಸಂರಕ್ಷಣಂ ಕುರು.